्यायम् प्रकृतित्रिगुणमुलु श्रीभगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानान ज्ञानमुत्तमम् यज्ञात्वा मुनया सर्वे परां सिद्धिमतो मितो गताः इदम् ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यतन्ति मोन ब्रह्म तस्मगर्भम तदम्यहम संभव सर्वूता तो भारत सर्वोनिशुकांते संभव यां त्रह्म महदोन अहम बीज प्रदाता सत्वं रजस्तमा इति पुनः प्रकृति संभवा निबद्धन्ति महाबाहो देहे देहे निमव्ययम् तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखा संगेन बद्नाति ज्ञान संगेन चानग रजो रागात्मकं विद्धि तृष्णा संग समुद्भवं तन्नी बद्नाति कौन्तेय कर्म देहिनम् नम स्वज्ञानजंबिती मोहनं सर्वदेहिनां प्रमादालस्य आलस्य निद्राबी तन्निवद्नाति भारतं तत्त्वं सुके संजयति रजः कर्मनि भारतं ज्ञानमावृत्य तुत्मह प्रमादे संजयत्युत रजस्तमासिभू भूयात् भवति भारतं रजस्तत्वं तमश्चैव तमः सत्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्याद् विवृद्धम् सत्त्वमित्युता लोभः प्रवृत्तिरारम्भः कर्म नाम समस्पृहा रजस्येतानि जायन्ते विवृद्धे परतर्षभा अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमसेतानि जायन्ते विवृते कुरुनन्दना यदा सत्वे प्रवृत्ते तु प्रलयं याति देह बृत् तदोत्तमविधां लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मण सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं, फलं दुःखम् अज्ञानं तमस फलम् सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहो तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्त मध्ये तिष्ठन्ति राजसा जगन्यगुणवृत्तिस्त अधो गच्छन्ति तामसाः नान्यं गुणेभ्य कर्तारं यदा द्रष्टानुपश्यते गुणेभ्यश्च परं वेत्ति मद्भावं सोधिगच्छति गुणानेतानतीत्यत्री देही देह समुद्भवान् जन्ममृत्युजरा दुःखैपि अर्जुन उवाच कैर्लिङ्गैतॄन् गुणानितान्नतीतो भवति प्रभो किमाचार कथं चैतान्त्रीवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्वो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येवं यौवतिष्ठति निङ्गत् समादुःखसुखं स्वस्थः समालोष्टास्म कञ्चनः तुल्यप्रिया प्रियो धीरा तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतस उच्यते मंचयो व्यभिचारेण भक्ति योगेन सेवते सगुणान समतीत्यैतान् ब्रह्म भूयाय कल्पते ब्रह्मनो हि प्रतिष्ठाहम् अमृतस्य यस्य च शाश्वतस्य च धर्मस्य सुखस्य एकांतिकस्य च त्रा श्रीमद् भगवद् गीता इच्छा